माता रामो मत्पिता रामचन्द्रः, स्वामी रामो मत्शिखा रामचन्द्रः, सर्वस्व मे रामचन्द्रो दयालु, नान्यं जाने नैव जाने न जाने। रामाय रामभद्राय रामचन्द्राय वेदसे, रघुनाथाय नाथाय ससीतायाः पतये नमः। ससीतारामाभ्यां नमः। एकदन्तेण ध्यायो ध्यानार्थिक पाणि समर्पयामि। पुनः हाथ में एक फूल लेकर के भगवान श्याम सदाशिव शंकर भगवान का ध्यान करें। ओम नमः शंभवाय च मयो भवाय च नमः, शंकराय च मस्कराय च नमः, शिवाय च शिवतराय च, गंगातरंगरमणीय जटाकलापं गौरी निरंतर विभूषित वामभागं, नारायण प्रियमदंगमदापहारं वाराणसीपुरपतिं भज विश्वनाथं, सानन्दवानन्दवने वसन्तम् आनन्दकन्दमृतपापवृन्दं, वाराणसीनाथ मम नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। ध्यायो ध्यानार्थिक पाणि समर्पयामि। ले लीजिए। चलिए पुनः हाथ में एक चप्पू ले भगवान नंदीश्वर भगवान का ध्यान करें। हरि ओम मा ओम आयंगौः प्रसक्रमीदसदन्मादरं पुरः पितरं च पृन्नस्वः। ओम भूर्भुवस्वः श्री नंदीश्वराय नमः। एकदंत्रेण ध्यायो ध्यानार्थिक पाणि समर्पयामि। भगवान नंदीश्वर पे समर्पित करें। पुनः हाथ में एक चप्पू लेकर के भगवान कार्तिक भगवान का ध्यान करें, स्कंद देवता का। ओम यदकंद्रः प्रथमं जायमाना उद्यासं तदा उत्तुबापुरीघादौ सेनस्य पक्ष हिरण्यस्य बाहु उपस्थ्यं महिजातं ते अर्वन्ना। ओम भूर्भुवस्वः स्कंधाय नमः, खजाननाय नमः। ध्यायो ध्यानार्थिक पाणि समर्पयामि। शंकर जी के सामने समर्पित कर दीजिए। पुनः हाथ में अक्षत फूल लेकर के भगवान कुबेर देवता का ध्यान करें। ओम वयगुं सोम व्रते तव मनस्तनोख विवृतः प्रजावन्तः सचेमहि। ओम भूर्भुवस्वः कुबेराय नमः, धन्दाय नमः, कोशाध्यक्षाय नमः, धनाध्यक्षाय नमः। ध्यायो ध्यानार्थिक पाणि समर्पयामि। चढ़ा दीजिए। पुनः हाथ में अक्षत फूल लेकर भगवान वीरभद्र देवता का ध्यान करें। हरि ओम भद्रं कर्णेभिः श्रूयाम देव भद्रं पश्येम चमरजद्राः स्थिरहिरङ्गैस्तुष्टुवाग्गुंसतनो बिभर्षि महिदेव हितं जदायुः। ओम भूर्भुवस्वः श्री वीरभद्राय नमः। एकदंत्रेण ध्यायो ध्यानार्थिक पाणि समर्पयामि। पुनः हाथ में चप्पू लेकर भगवान नागराज देवता का ध्यान करें। हमारे कुंडली में, परिवार की कुंडली में कोई काल सर्प योग जैसे बन रहे हो तो वह दूर हो, और कोई भी ग्रह अगर अरिष्ट हो वह अनुकूल हो, काल सर्प जैसे दोष समाप्त हो, हर प्रकार से मंगल करें। ओम नमोस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अंतरिक्षे जे दिवतेभ्यः सर्पेभ्यो नमः। ओम भूर्भुवस्वः श्री नागराजाय नमः, तक्षकाय नमः, कर्कोटाय नमः, कुलसायुधाय नमः, शंखपालाय नमः। ध्यायो ध्यानार्थे पुष्पाणि समर्पयामि। नागराज पे चढ़ा दें। पुनः एक श्वेत पुष्प लेकर के, सफेद फूल लेकर के, श्वेत पुष्प लेकर के भगवान भोलेनाथ जी का ध्यान करें। ओम गिरीशं गणेशं गले नीलवर्णं गवेन्द्रादिरूढं गुणातीतरूपं भवं भास्वराभस्मनाभूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रं, भवानी कलत्रं भजे पञ्चवक्त्रं। वागर्थाविव संपृक्तौ वागर्था प्रतिपत्तै जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ओम भूर्भुवस्वः सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। ध्यायो ध्यानार्थे अक्षुष्पाणि समर्पयामि। चढ़ा दीजिए। ऐसे सभी को दिखा करके, गणेश जी को गणेश जी का दिखा करके। चार तुम भी चढ़ाओ, दोनों लोग पूजा करेंगे। हरि ओम मातृपादोर्दौदैर्पुरुषः पादोषेह भवद्पुनः ततो विखमं विग्रामशस्नानसनेयभि पाद्यार्गाचमनीयम् स्नानीयं सर्वांगे स्नानीयं जलं समर्पयामि। श्री श्याम शिवा शिवाय नमः। उसी से शंकर जी के ऊपर चढ़ाई थोड़ा। हरे धार बनाई। हाँ। ओम देवसेतवाशापिदुः प्रसवेशिनोर्बाहुभ्यां पूषणो हस्ताभ्यां सरस्वती वाचो जन्तुरतन्द्रेयं पाद्यार्घ आचमनीयम् स्नानीयं जलं समर्पयामि। शाम्ब सदाशिवाय नमः। सा परिवाराय नमः। सा प्रकराय नमः। हरे ओम। हरि ओम मा ओम दधिक्रभ्यणो अकारिकं श्रोरसस्य वाजिनः सुरभिनो मुखाक प्राण आयुगुंसारिखत। ओम शाम्ब सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। अधि दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदक स्नानम्। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जुब्बः शिवतमो ऋषितस्य भाजयते हनः उस्तेरेव मातरः तस्मा अरङ्गमामवो यक्षयाय जिन्वथ आपोजन यथा च नः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नाने अनघृतस्नानम्। ॐ घृतं मीमक्षिघृतामस्यायोनिर्शीते घृतो घृतामावस्याधाम आनुखावाधामावाह मादाय समस्वाह कृतं ब्रेखं वक्षाहव्याम्। ॐ शाम्ब सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदक स्नानम। एक एक आचमनी शुद्ध जलम। ओम आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते अथ मधु स्नानम। ॐ मधुपादारितायते मधुचरन्त सिन्धवः माधवीर्नः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं राजाः मधिध्योरस्तु नापिता मधुमानो वनस्पतिर्मधुमा अस्तसूर्यः माधवीर्गावो भवन्तु नः। ॐ मधुस्नानं समर्पयामि। ओम भूर्भुवस्सुः सदाशिवाय नमः। सापरिवाराय नमः। साप्रकराय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानम्। ॐ आपोहिष्ठामायो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे शुद्धोदकस्नानं समर्पयामि। पयः स्नानम्। ॐ पायः पृथिव्यां पाय औषधीः पायो दिव्यान्तरिक्षे पायोधाः पायस्वतिः प्रदिशः सन्तु महजम्। श्याम सदाशिवाय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते शुद्धोदकस्नानम्। ॐ देवस्याय तवाशवितुः प्रसवेशिनोर्बाहुभ्यां पूषणो हस्ताभ्यां सरस्वत्यै वाचो जन्तुरतन्त्रेयम्। ओम भूर्भुवस्वः आवाहित देवी देवताभ्यो नमः। श्री श्याम सदाशिवाय नमः। सपरिवाराय नमः। सपरिकराय नमः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते शर्करा स्नानं। हरे ओम। ओम अपागुं रसमुदवयस्य गुं सूर्यसन्तगुं समाहितं अपागुं रसस्यं योरस्तम्भो गृह्णातमुपग्रहाय सेन्द्राय तं जुष्टदमं। श्याम सदाशिवाय नमः। सपरिवाराय नमः। सपरिकराय नमः। शर्करा स्नानं समर्पयामि। शुद्धोदक स्नानं बढ़िया से स्नान करके गिरा दीजिए। फूल माला सब नीचे कर दीजिए। ओम आपो हिष्ठामायो भुवस्तान ऊर्जे दधातन माहेराणाय चक्षसे जब्बः शिवतमो रस्यत्स्य भाजयते हनः उस्तीरेव मातरः तस्मा अरङ्गमामवो यक्षायाय जिन्वथ आपो जन्यथाचनः। शुद्धोदक स्नानं समर्पयामि। वस्त्रोप उपवस्त्रम्। ओम सुजातो ज्योतिघः सहशर्मबरूतम सदवस्वाह वासो अग्ने विश्वरूपगुं संव्यासविभावसु इवाश्वासाः परवीत आग आत्सुश्रेयान् भवति जायमानः तं धीरसः कवयो उयन्ति स्वाद्यो मनसः देवयन्तः। वस्त्रोपवस्त्रं समर्पयामि। आवाहित देवी देवताभ्यो नमः। वस्त्रान्ते एक कलश पे वस्त्रान्ते एकांग आचमनीयं जलं समर्पयामि। एक आचमनीय जल। यज्ञोपवीतं पहनामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेया सहजं पुरस्ता आयुष्यमग्रं प्रतिमोच शुभ्रं यज्ञोपवीतं बलमास्तु तेजः। यज्ञोपवीतं बलमास्तु तेजः। यज्ञोपवीतम् उपहनामि। यज्ञोपवीतान्ते यज्ञोपवीतान्ते एकांग आचमनीयं जलं समर्पयामि। एक बार जल। चंदनं विलेपयामि। तीनों जी ऐसे ही। ओम तां गन्धर्वा अघनस्तामिन्द्रस्तां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्क्षमादमुच्यत गन्धर्वस्त्वा विषवसोः पारिदाधातु विषवस्यारिष्टे जजमानस्य परधि तस्यार्घ्नरिड एज्जिताः मित्रावरुणोत्तरादाः परिदधातु दुर्वीणधर्माणाः विश्वस्यारिष्टै जजमानस्य परधि तस्यार्घ्नरिड एज्जिताः। चंदनं विलेपयामि। चंदनान्ते अलंकारार्थे अक्षतान शंकर जी को सफेद चंदन, बाकी सभी जगह पीला चंदन। ओम प्रसद्या भस्माना जो निम पश्च पृथ्वी मग्ने सगुं सुज्जमात्रभिष्टवन ज्योतिखमान पुनराशद। ओम भूर्भुवस्वः अद अलंकारार्थे अक्षतान् समर्पयामि। अक्षताश्च सुरश्रेष्ठ कुंकुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। अलंकारार्थे अक्षतान् समर्पयामि। एक बीच वाला माला दीजिएगा। ओम भूर्भुवः, इसके पीछे वाला, हाँ। अथ नहीं वो नहीं, उसको रहने दीजिए। पुष्पम पुष्पमालाम हरि ओम माल्यादीन सुगंधीनि, माल्यादीन सुगंधीनि मालित्यादीन वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। पुष्पं पुष्पमालां समर्पयामि। पुष्पं पुष्पमालान्ते दूर्वांकुर दूर्वा। ओम कांडात् कांडात् पारोर्हन्ते पारुखः पारुखस्परे एवानो दूर्वे प्रतानुसहस्रेण सतेन च दूर्वांकुरान् सुहृतान् मृतान् मांगल्यप्रदान आनीहितास्त्वं पूजार्थं गृहाण परमेश्वर। दूर्वांकुरान् समर्पयामि। बेलपत्राणि ओम नमो बिल्मिने च कवचिने च नमो वर्मिणे च बरूथिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चातिधायुधं त्रिजन्म पापसंहारं बिल्वपत्राणि अर्पणं। बिल्वपत्रान्ते सिंदूरं विलेपयामि। सिंदूर ओम सिंधूरिव प्रध्वनि सुघनाशो पादप्रमीयः पतयन्ति जहवाः। घृतस्य धारा अरुको नवाजी काष्ठान् भिन्दन्नूर्मिभिः पेन्वमानः। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यतां। सिन्दूरं विलेपयामि। सिन्दूरान्ते नानाप्रमलद्रव्यान् अबीर्नामकं चूर्णम् अबीर्गुलाल। ॐ महेरिव भोगैः प्रचेति बाहुं जाय हेतिं परिबाधमानः हस्तग्नो विषवायुना निविद्वान् पुमान् पुमागुं संपरिपाद विश्वतः। अबीरं चागुलालं च हरिद्रादशमन्वितं नानापरमद्रव्यं गृहाण परमेश्वर। अबीरं चागुलालं च चोवाचन्दनमेव च अबीरेण अर्चितो देवायतः शान्तिं प्रियक्ष्मि। नानापरमद्रव्याणि समर्पयामि। आवाहित देवी देवताभ्यो नमः। श्री शाम्बचला शिवाय नमः। शापरिवाराय नमः। शापरिकराय नमः। नानापरमद्रव्याणि समर्पयामि। सुगन्धितैल इत्रं विलेपयामि। हरि ओम। ॐ द्रुपदादिव मुमुच्चानः शिवानस्नातो मलादिव पूतं पवित्रेण्यवज्यमापः शुद्धेन्तु मैनशः। त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामुतः। सुगन्धितैल इत्रं विलेपयामि। इत्रान्ते धूपं प्राज्वाल्य ये जीवन है मेरा, मैं कैसे तुम्हारी शरण छोड़ दूं। तेरी दया पर ये जीवन है मेरा। हरि ओम। अस्वस्यत विष्णुः शकनद्धूपयामि देवयजने पृथिव्याः मखायतव मखतव शीर्षणे। अस्वस्यत विष्णुः शकनद्धूपयामि देवयजने पृथिव्याः मखायतव मखतव शीर्षणे मखायतव मखसतव शीर्षणे मखायतव मखसतव शीर्षणे। ॐ वनस्पतिरसोदभूतो गन्धाढ्यो गन्धोत्तमः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। धूपम् आग्रापयामि। धूपान्ते प्रत्यक्षदीपं सन्दर्शयामि। ओम भूर्भुवस्सुः आवाहित देवी देवताभ्यो नमः। श्री गणेशम्बिकाभ्यां नमः। अपांपते वरुणाय नमः। श्री सीतारामाभ्यां नमः। सापरिवाराय नमः। सापरिकराय नमः। श्री सांबसदाशिवाय नमः। धूपम् आग्रापयामि। धूपान्ते प्रत्यक्षदीपम्। ओम चंद्रमा अप्संतरा सुपर्णो धावते दिवि रयिं पिशङ्गां बहुलां पुरुषप्रियगुं हरिरेति कनिक्रदत। ओम इदगुं हविः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं सुस्तये आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनिः अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो अस्मासु धत्तः। ॐ शार्जं चावर्तसंयुक्तं मणिनायोजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां निर्याद्घोरात् दीपो ज्योतिर्नमोऽस्तु ते। ॐ आरार्थ पार्थिवगुं राजाः पितृप्रायधामभिः देवाः सदागुं बृहति वितिष्ठत आत्वेखं वर्तते तमः। धूपम् आघ्रापयामि प्रत्यक्ष दीपं संदर्शयामि। धूपान्ते दीपान्ते जलेन शीतलीकरणम। एक बार जल गिराइए, हाथ धोलिए। जलेन शीतलीकरणम हस्तौ प्रक्षाल्य नैवेद्यं निवेदयामि। गणेश जी के सामने हाथ लगा लीजिएगा। ओम अन्नपतेन श्यनो देहनमिव स्मीडाः प्रपदातारं तारिक ऊर्जं नोद्धेह द्विपदे संचतुष्पदे नैवेद्यं निवेदयामि। आहार भोज्यं समर्पयामि, भक्ष्य भोज्यं समर्पयामि। नैवेदान्ते पंच आचमनीयं जलं पंचग्रास मुद्रां प्रदर्शयित। पानी 5 बार गिरा यहीं गिराइए। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानीयम् उत्तरापोषणं जलं समर्पयामि। हृत्फलानि। ओम इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवे जन्मन् जन्मनि। हृत्फलान् समर्पयामि। फलान्ते एकांग आचमनीयं जलं समर्पयामि। हरि ओम मा उतस्मासु द्रवतस्तोरण्यतः प्राणन्नवेरनवात प्रगर्धिनः सेनस्य बद्धजतो अङ्कसम्परिदधिक्राभ्यणा सहोर्जातरितृतः स्वाहा। मुखवासार्थे एलालवंशै सफलताम्बूल पत्राणि समर्पयामि। अतकृतायाः पूजायाः साधुनार्थे द्रव्यदक्षिणाम्। ओम जद्दत्तं जदपारादानं ददपूर्तं जाश दक्षिणाः तदग्निर्वैशवकर्मणः स्वरदेवेषु नो दधत। हिरण्यगर्भगर्भस्थं हिमबीजं विभावशो अनन्तपूर्णफलदं यतः शान्तिं प्रियक्षमे। कृतायाः पूजायाः साधुनार्थे द्रव्यदक्षिणां समर्पयामि। हस्तेन परिक्रमाम। ओम यानि काञ्च पापानि जन्मान्तर्गतानि च तानि श्रमाणि विनश्यन्तु प्रदक्षिणां पदे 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 पदेभ्यो परिपूजकेभ्यो सद्यो स्वमेधा विफलं ददाति तां सर्वपापाक्षयहेतुभूतां प्रदक्षिणां ते परितः करोमि। हस्तेन परिक्रमां समर्पयामि। आवाहि देवी देवताभ्यो नमः। अतः मंत्रपुष्पांजलिं प्रार्थयेत। हाथ में अक्षत फूल लेकर के भगवान गणेश जी, माता गौरी जी, वरुण देवता, श्री शंकर भगवान जी से प्रार्थना करें। ओम जजनेन जन्मयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नातेहनाकं महिमानः सचन्द्रयद्रपूर्वे साध्याः शान्तिदेवाः। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय सुतयज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्तप्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायक। लंबोदरं नमस्तुभ्यं सततं मोदकप्रियं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तां विघ्नशत्रुदलनेति च सुन्दरेति भक्ता प्रयेति सुखदेति फलप्रदेति विद्याप्रदेति गहरेति चैस्तवन्ति तेभ्यो गणेश वरदो भव नित्यमेव। त्वां वैष्णवी शक्ति अनन्तवीर्य विश्वस्य बीजं परिमास्य माया सम्मोहितं देवि समस्तमेतत् त्वां वै प्रसन्ना भुवि मुक्तहेतु। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमंगलाय सुपाशहस्ताय झकासनाय जलाधिनाथाय नमो नमस्ते। या श्री स्वयं सुकृतीनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु बोधि श्रद्धाश्यतां कुलजनप्रभवस्य लज्जा तां तां नतास्म परिपालय देवी विश्वम्। शीस पे गंग है कंठ भुजंग है कोटि अनंगल जामने वाले। अरे हाथ त्रिशूल है नासक शूल वहीं डमरू के बजावने वाले। मृग छाल सुशोभित है कट पे मृग छाल सुशोभित है कट पे और भक्त की लाज बचावने वाले। मही शंकर की महिमा है अपार ये दानी बड़े हैं बड़े भोले भाले। शंकर की महिमा है अपार ये दानी बड़े हैं बड़े भोले भाले। नाना सुगंध पुष्पाणि यथा कालु भवानी चा पुष्पांजलि रमया दत्त गृहाण परमेश्वर गृहाण महेश्वर। आवाहित देवी देवताभ्यो नमः। प्रार्थना पूर्वक चरण कमलेश अनंत कोटि मंत्र पुष्पांजलि समर्पयामि। नमस्करोमि प्रणत प्रणमाम्यहम्। बोले शंकर भगवान की जय, गणेश भगवान की जय, वरुण देव भगवान की जय, श्री सीताराम चंद्र भगवान की जय। अथ न्यासो विधेयः। न्यास करिएगा। हरि ओम मनोज्योतिरजुखदामाचस्य बृहस्पतिर्चदिन्यामिमं तानो त्वरिष्टञ्चदिनगुंसामिमं दधादो विश्वैदेवासह्यमादयन्त। ॐ प्रतिष्ठ ॐ हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतुधेनुमिव संबाहुव्यं धमति सम्पात्रेर्द्याव संबाहुव्यं धमति सम्पात्रेर्द्याव भूमि जनयन् देव एकः नेत्रत्रावष्ट। ॐ मानस्तोकेत्तनये मान आयुख्यमानो गोकुमानो अस्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधिर्हविस्मन्दः सदामिदवा हवामहे अस्त्राय फटो। अथ ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं प्रसमृगवराभेति हस्तप्रसन्नं पद्मासीनं समन्तास्तु अस्तुतममरग्रहणव्याघ्रकृतिं वशानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं शाम्ब सदाशिवाय नमः। प्रार्थनापूर्वक मंत्रपुष्पांजलिं अनन्तकोचरणकमलेषु मंत्रपुष्पांजलिं समर्पयामि। नमस्करोमि प्रणमाम्यहम्। बोले शंकर भगवान की जय। चलिए ये कब बीच में रख दो भैया, शरीर जल मिला बीच में वो थाली हटा दो। आधा पलट दो। कैसे डालोगे? इससे हो जाएगा। हरि ओम। ओम भूः ओम भुवः ओम स्वः ओम स्वः ओम भुवः ओम भूः। भर दीजिए दोनों में। गणेश जी को देखिएगा। हरि ओम। ओम गणानान्तवा गणपतिगुं हवामहे प्रियाणान्तवा प्रियपतिगुं हवामहे निधीनान्तवा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भधाम त्वमजासि गर्भधाम गायतरे त्रिष्टुप्जागतीयानुष्टुपङ्क्त्याशाः बृहत्सणीः काकपसूचिभिः सम्यन्तदव त्रिपदाजाश्चतुष्पादास्त्रिपादा जाश्चषट्पादाः विछन्दा जाश्च छन्दाः सूचिभिः साम्यन्तदव सहस्तोमाः सह छन्दस आवृताः सह प्रमारिकयाः सप्तदैव्याः पूर्वे खं पन्थामनुदृश्यधीरा अन्नबाले भीरे रथियो नारसमिन्न जग्रदो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमज्योतिखं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीखिडो जदने क्रीडवन्त विदते क्षुधीराः जदपूर्वं चक्षमन्तः प्रजानन्तन्मे मनः शिवसङ्कल्पमस्तु जतप्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जिज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिर्सवानि भजन्नमानुख्यान् नानीयते भीषुभ्रवाजिन इव हृत्प्रतिष्ठं जदजिरञ्जभिष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम्। सहस्रशीर्षा पुरुषः सहस्राक्षाः सहस्रपातः भूमिगुं सर्वात्प्रसवत्तिष्ठदाशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यक्षभव्यम् उदामृततमस्ये सानुजदन्नेनातिरोहति एतावान्स्य महिमातो जायांश पुरुषः पादोऽस्य विषवा भूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध्व उदयत् पुरुषः पादोऽसेहा भवत् पुनः ततो विक्रमं विक्रामशासनं नसने अभिततो विराट जायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमतो पुरः तस्माज्ज्ञा सर्वहुतः संभृकं पृखदाज्यं पशुस्ताश्चक्रे वायव्या नारायणग्राम्याश्च तस्माज्ज्ञा सर्वाहुतारिचः सामानि चिरे छन्द गुंसि चिरे तस्माद्याज तस्माद्दाजायत तस्माद्दसवा आजायन्त जे केचो भयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः तां जिज्ञं बारहिक प्रोक्षन् पुरुषं जातं क्रतः तेन देव अयजन्त साध्यारिखयश्च जे पुरुषं व्यदधो कतिधा व्यकल्पयान्नामुखं किमस्यासीत् किं बाहो किमोरुपादा उच्येति ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरुतस्य यद्वैश्यः पृथिव्याः अजायत चन्द्रमा मनसो जातचक्षुषोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शीर्षणौर्द्यौः समवर्तत पदिभ्यां भूमृतिशः श्रोता तथा लोकान् अकलवयान्नायुधपुरुषेणः विगादेव जज्ञमदन् वशवसन्तोषासीदज्जङ्घ्रिसमाहितमाः शरद्भिः सप्ताशास्तन् परिधयस्त्रिः सप्तसमिधाः कृताः देवजिनयन्तन्वाना अबध्नन् पुरुषं पशुं जुदनेन जिज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नादि हनाकं महिमानः सचन्द्रयद्रपूर्वे साध्याः शान्तिदेवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवतताग्रे तस्य तुष्टा विद्युद्रूपमेति तन्मर्तस्य देवतवमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विद्युद्गातु मृत्युमेति नान्यः पन्थ विदते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्त धीरास्तस्मिन् हतस्त्रभुवनानि विश्व जो देवेभ्या आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्म ये रुचं ब्राह्मण जनयन्तो देवा अग्रे तद्ब्रुवन्न ब्राह्मणो विद्यतस्य देवा असन्वसे स्त्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वेन छत्राण्यरूपमस्मिनो व्याप्तम् ईशन्निखाडामुं मयिखाडा सर्वलोकं मयिखाडा हरिः ॐ आशुः शिशानो वृखवो नभिमोघनघनः चोभणचरखडीनाम संक्रन्दनो निमिख एकवीरः शतगुंसेना अजय साकवीन्द्रः संक्रन्दनेन निमिखेण जुषुना जुद्गारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तसहध्वं जुधो नर युकुहस्तेन विष्णुना स युकुहस्तैः स निखङ्गिभिर्वसि सगुं सृष्टा स युध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहो सद उग्रधन्वा प्रतहिताभिरस्ता बृहस्पते परदीया रथेन रक्षोहामित्रान् अपबाधमानः प्रभञ्जनसेना प्रमिडो जुधा जन्स्माकमिद्यपिता रथानां बलज्ञा अस्तवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसदवा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोपितगोत्रभिदं गोपिदं वज्रबाहुञ्जयन्तमप्रमीडन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्वरिन्द्रः दुचवनः पृतनाखाढ युद्धो अस्माकगुंसेन अवत प्रियतसो इन्द्र आशान्नेता बृहस्पति दक्षिणः जिनः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य रात्न्या आदित्यानां मरुतगुंस्रध उग्रह्म महामनसम्भुवनच्यवानां घोखो देवानां जयतामुदस्थात ऊर्ध्वरेखायां मघवन्ना युधानिशतवानां मामकानां मनगुंसे उदवृतहन्वाजिनाम् वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समृति खुध्वजि कुष्माकञ्जा इकवस्त जयन्तु अस्माकं वीरा उतरे भवन्तस्मा उदेवा अवताह वेगु अमेघाञ्चितं प्रतिलोभयन्ते गृहाणाङ्गन्नोपरेः अभिप्रेह्यनृतः हृतसुशोकैरन्धेनामित्रात्तमसा सचन्तम् अवसश्चा परापतस्रभ्यै ब्रह्म सगुंसिते गच्छन्मित्रन्न प्रपद्य स्वामामिखं कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म जक्षतो उग्रावः सन्तु बाहवो न दृखया जथा सत असौजा सेना मरुकः परेखामभ्यैति न ओजसस्पर्धमान ताङ्गुह तत सम्पव्रतेन जथामि अन्नो अन्नन्न जानन जत्रबाणाः सम्पतन्ति कुमारविशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जक्षतु स्वाहा शर्म जक्षतु मर्माणि ते ब्रह्मणा। सादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वर्यो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। हरिः ओम। विभ्राज बृहत्पिबतु सौम्यं मधवायुरदधुन्यपदब्बृहोदां जो अभिरचतमन प्रजाः पुपोघ पुरुधा विराजति उद्यं जातवेदसं वहन्ति केतवः दृशे विश्वाय सूर्यं येना पावकचक्षसभुरैणन्तं जनाौ अनुतं वरुण पश्यसि दैव्यावद्वर्यो आगतगुणतेन सूर्यतचमदवच्चिदनगुं सामञ्जाधि तं पृणधायम्बेन चित्रं देवानां तं पृणध पूर्वधव्यसवदे मदज्येष्ठध तिम्बरहि खदगुं सर्विदं प्रतीचीनं वृजनन्दोहसे धुनिमासं जयन्तमनुयासु अयं वेन चोदयत प्रश्नगर्भा ज्योतिर्जरायुरजसुभिमाने इमं पागुं सङ्गमे सूर्यस्य सुन्न विप्रामतिभिरिहन्ति चित्रं देवानां मुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आपराद्या वा पृथिवी आन्तरिक्षगुं सूर्य आत्मा जगतत्वकच आन इडाप्यरविदते सुसतिर्सबान्नरः सविता देव एतो अपि जथा जुवानो मसथानो विषमं जगदभिपदवै मनीख दद्यकच वृत्तहन्नुदगा अभिसूर्य सर्वं तदिन्द्र तिब्बसे तरणि विश्वदर्शतो ज्योतिष्कर्षि सूर्य विषममा भासिरोचनं तत् सूर्यस्य देवता तन्महित्वं मधया कर्तोरपि तत्गुं संजभार जदेद इत्तहरितः सदस्तादादात्री वासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्य भीचक्षे सूर्यो रूपं क्रियते द्यौरूपस्ते अनन्तमन्यदुषदस्य पाजः किरणमन्यध्वरितः संभरन्ति बलमः अस्य सूर्यभजद्यमः अस्य महस्ते सतो महिमा वनस्ते द्वादेव महा अस भट सूर्यस्रवसमः अस्य चित्रादेव महा असि मन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यां श्रायन्त इव सूर्ये विश्वेदिन्द्रस्य पक्षादब्बसूनि जाते जनमान ओजस प्रतिभागन् नदिधिम्म अद्य देवा उदितः सूर्यस्य निरगुंहसः पिप्रता निरवद्यात् तन्नो मित्रवरुणो मामहन्तमादितिः सिन्धुः पृथिवी उत द्यौः आघ्नेन रजसा प्रतमानो निवेशयन्नामृतं मृतं च हिरण्येन सविता रथेन देवो यात्य भुवनानि पश्यन्। हरिः ओम। ॐ भूः ॐ भुवः ॐ स्वः ॐ स्वः ॐ भुवः ॐ भुः। हरिः ओम। नमस्ते रुद्रमन्यव उतोद इकवे नमः बाहुभ्यां मुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्नव सन्तमया गिरिसन्ताभिचाकशीः जामिकुं गिरिसन्तहस्ते विवक्षतवे शिवाङ्गित्रातां कुरु माहि गुंसेः पुरुखं जगतम् शिवेन वचसा त्वां गिरिसाक्षब्बदामसि जथानः सर्वमि जगदक्षमगुं सुमना असत अद्यावोचदधिभक्ता प्रथमो दैव्योऽभिकका अहिश्च सर्वाञ्जं भयन्त सर्वासु जातगुं धान्यो धराचेः पराशुव असौजस्ताम्रौ अरुण उत बभ्रुः सुमङ्गलः ये चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैकगुं हेज इमहे असौजो बसर्पति नीलग्रीवो विलोहितः उतैनाङ्गोपा अदृशन्नदृशन्नुदहर्जः सदृष्टो मृजयाति नः। नमोस्त नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य स्तवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वस्तुमुभयोराग्न्योर्जाम्याजाश्च ते हस्तैखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो वाणवा उत अनेशन्नस्य जा इखव आभूरस्य निकङ्गधिः। ॐ देवशतवा सविदुः प्रसवेशिनोर्बाहुभ्यां पूषणो हस्ताभ्यां नमः संभवाय च मयो भवाय च नमः शंकराय च मस्कराय च नमः। नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यं मुतदे नमः जाते रुतशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरि सन्ताभिचाकसेः जामि खुङ्किरि सन्तहस्ते विपक्षतावे शिवाङ्गिता तां कुरु माहि गुंसेः पुरुखं जगतः शिवेन वचसा ताङ्गिरिसाक्षब्बदामसि जथानः सर्वमिजक्षमगुंसुमना असत अध्यावोचदधिभक्ता प्रथमो दैव्यो विकका अहिश्च सर्वान् जम्भयान्त सर्वाश्च जातगुं धान्यो धराचेः पराशुभ असौजस्ताम्रौ अरुण उत बभ्रुः सुमङ्गलः जय चैन गुं रुद्रा अभितो दीक्षश्रिताः सहस्रशो वै खग्गुं एज ईमहि असुज्जुब्बसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् नदृशन् नुदहर्जः सदृष्टो मृजयाति नः नमोस्त नीलग्रीवाय सहस्राक्षाय मीढुके अतो जे अस्य शतवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वस्तुमुभयोराक्तन्योर्जाम्य जाश्च ते हस्तैखवः पराता भगवो वपविजन्धनुः कपर्दिनो विशल्लो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गतिः जाते हेतिरमिधुष्टमहते बभुपदैधनुः तयास्मान् विश्वतदक्षमक्षमया परिभुजा परिते धन्वनो हेतिरस्मान् वृक्तविश्वता अतो जा इक्षुतिस्तवारे अस्मन्निधेहि तम्मा अवत्य धनुष्टकुं सहस्राक्षासते खुदेन्यशीर्षशैलानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महन्तमुत्तमानो अर्भकं मान उक्षन्तमुत्तमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तान्नो रुदरीरिखः मानस्तोके तनये मान आयुख्यमानो गोखुमानो अश्वेखोरीरिखः मानो वीरन्नुद्रभामिनो वज्रहविष्मन्तः शतमितवाहवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सुस्पिञ्जरायतु खिमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बहुलसाय अभ्याधिने नानानां पतये नमो नमो भवसहिते जगतां पतये नमो नमो रुद्रायाता तथायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय अस्तपतये वृक्षाणां पतये नमो नमो भुवन्ते वारिवर्षितयोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृतस्नायतया धावते स्तवानां पतये नमो नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभास्तेनानां पतये नमो नमो निचेरवे परिचरणानां पतये नमो नमो वञ्चते परिवञ्चते स्थायुनां पतये नमो नमो निखङ्गिणे इखिधिमते कराळां पतये नमो नमः श्रीकाभ्यो जिघगुंसदभ्यो मूसुरतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्यो विकृन्तानां पतये नमो नमः नम उक्रे किडे गिरिचराय कुलुञ्चानां पतये नमो नमः इखमद्भ्यो धन्वाय बिचवो नमो नमः आतनवानेभ्यः प्रतिदधानेभ्यः नमो नमः आयुष्भ्यो युष्भ्यो नमो नमः विशुद्भ्याभितभिचवो नमो नमः सप्तभ्यो जागृतभिचवो नमो नमः सायानेभ्य आसेनेभ्यचवो नमो नमो नमस्तभ्यो धावतभिचवो नमो नमः सभाभ्यः सभापतिभिचवो नमो नमो स्वेभ्यो सपतिभिचवो नमो नम अव्याधिनिभ्यो विविधयन्तिभिचवो नमो नमः उग्राभ्यस्त्रिगुंहतिभिचवो नमो नमो गणेभ्यो गणपतिभिचवो नमो नमो भ्रातेभ्यो भ्रातपतिभिचवो नमो नमो ग्रसेभ्यो। गिसपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथिभ्यश्च वो नमो नमः। क्षत्रिभ्यः संगृहीतेभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमो नमः। नमतक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्ममारेभ्यश्च वो नमो नमो निखादेभ्यः कुञ्जुचदेभ्यश्च वो नमो नमः। स्वानिभ्यो मृगेभ्यश्च वो नमो नमः। स्वभाभ्यः स्वपतिभ्यश्च वो नमो नमो स्वभाभ्यः स्वपतिभ्यश्च वो नमो नमो। भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो। नीलग्रीवाय च सितकण्ठाय च नमः। कपर्दिने च पिप्तकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। ग्रीशाय च शिवपिष्टाय च नमो। मिधुष्टमाय चेखुमते च नमो। हर्ष्वाय च वामनाय च नमो। बृहते च वर्षीयसे च नमो। वृद्धाय च सवृद्धे च नमो। ग्रेयाय च प्रथमाय च आसवी च जिराय च नमः। शीघ्राय च शिव्याय च नमः। ऊर्म्याय च वसन्याय च नमो। नादेयाय च दीप्याय च नमो। ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च परजाय च नमो। मदमाय च पगल्भाय च नमो। जघन्याय च बुधन्याय च नमः। शोभ्याय च प्रतिसर्जाय च नमो। जाम्याय च क्षेम्याय च नमः। श्लोक्याय च वसन्याय च नमः। ऊर्व्याय च सूर्व्याय च नमः। प्रणाय च प्रसदाय च नमः। उद्गुर्मणाय च विघ्नते च नमः। अखिदते च प्रखिदते च नमः। नमो नमो बहकिरीकेभ्यो देवानां हृदेभ्यो नमो वृत्केभ्यो नमो वृत्केभ्यो नमः। आनुहतेभ्यः त्रापे अन्धदस्पदे दरिद्रनीललोहिताम् आशां प्रजानयं मेघां पशूनां माभिरमारुं मोचनः किंचन ममत इमा रुद्राय तव शेकप्रदिने क्षयधीराय प्रभारामहे मतिः यथा समसत द्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे असमन्ननातुरम् जाते रुद्र शिवा तनुः शिवा विश्वाह भेखजि शिवर्ष्य भेखजि तया नो मृज जीवसे परिणोरुहेतृपरत्वयस दुर्मति रघायोः अवसिरामाममिदुष्टतोकाय तनयाय मृद मिदुष्टं शिवतं शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतं वसन् आचार पिनाक बिभ्रदागहि विकृत विलोहिता नमस्ते अस्तु भगवः। जास्ते सहस्रगुंहिततां निवपन्तु ताः सहस्राणि सहस्रसुबाहवोस्तवहेतयः तासामीशानुभगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जेरुद्रा अधिभूम्याम्ब तेखागुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्तृणवे अन्तरिक्षि भवा अधि तेखागुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवा।